आज तसच उपाशी आईनी तसच काम घेऊ मला काहीतरी भेटलं म्हणून तुम्ही माझ्या घरी या बघा हे तुम्ही तुम्ही पण पण घेऊन जा सुखी बरोबर आहे ना मला काही मिळालेलं आहे किंवा मिळत आहे म्हणून तुम्ही पण तुम्ही पण घेऊन जा तुम्ही सुखी राहा आणि मी सुखी राहतो अशा प्रकारे आज धम्मदेशना होणार आहे पहिली सुरुवात प्रीकरण पाठ घेऊन सर्वांनी हात जोडायचा आहे माझ्या पाठी बोलायचं आहे

न्दे ओका दत सबाधपराध कतं भन्दे खम तो मे भन्दे पि तथम पीका वंदे कास वादेन द्वारत न सपराधे वंदे कम तो मे भन्दे सहमदे ओकास अहम भन्दे शरण शी सती शीला पंचशीला ध्रम व्याग्रहवा कें भन्दे धीत मे तृतीय पी वंदे अहम बंदे शरण शेन सदी पंचशीला पंचशीलासा यहाँ अनुग्रह गीला शीला

नमो तस्य भगवतो अर्हतु सम्मा सम्बुधस् नमोतस्य भगवतो अर्हतु समुद्धस् उद्धं शरणं गच्छामि उद्धं शरणं गच्छामि धम्मं शरणं गच्छा नरणं गच्छामि सङ्गं शरणं गच्छामि यं विबुद्धं शरणं गच्छामि द्वितीयं विबुद्धं शरणं गच्छामि अ

गच्छामि बिसंगं तृदीय शरण गृली शरण गृतीय विसंग शरण गालागमन सम्पूर्ण वंदेन वीरमणिशिखा पदं समाधियामि अनादिपाद वीरमणिखा पदं समाधियामिदाना वीरमणि शिख पदं समाधयामि अधिन्यदाना वीरमणि शिखा पदं समाधियामि चारा वैरमणि शिख पदं समाधयामि कामेशममिच्छा चारा वीरमणि शिखा पदं समाधियामिषाव वैरमणि शिखा पदं समाधयामिषा वादा समाधियामि जमादना वेरमणिशिखा पदम सी शूरा मेरयम जमाद नीरमणिशिखा पदम साम शिंद शील धाम सा

सुगन्धिकाय वदनम् अनन्तगुणगन्धिना सुगंधी हंग पूजया तथागत बुद्धम ध्मं चुगत तमुवा धावो धा गे लंकाय जंबुदीपे दसपुरवरे नागलोक चूभे सभ्ये दस दिशे धातु वंदे बुद्धं दशबलतनुजं बोधि चेति नमामि वन्दामि चेति सुपतिष्ठितं सारिकथा सारिकदातु महाबोधि बुद्धरूपं सकलसदा सकलं सविजानेवरूपं सुजीवम् निमलचक्को गभिरघोषं घोरवण्डं सुखाय अभयचित्तं निभयकामं सुरतधर्मं सुपेम विरतरज्जन् सुजतनुतं भीमरावं सरामि भीमरावं सरामि भीमरावं सरामि तु साधु वरदान तु आद्यकुलभूषन्तु भीमराजा सकलविद्यापतिज्ञानसत्सङ्गति शास्त्रशासनमति बुद्धितेजा ಪಂಕಜ ನರವರಾ ವೃದ್ಧಾರ ಭಗವಂತ ಆಮು ಸಾಕರಾ ಭಕ್ತ ಸೋದಾರ ಸಂಗರಿ ಶಸ್ತ್ರೀ ಕಾಂಪಲಾ ಹರಿ ಉರಿ ರೌದ್ರ ರೂಪ ಮುಕ್ತಿಪಥಕೋಣತಾ ಜೀರ್ಣಸ್ಮೃತಿ ಝಾಳಿ ಉಜ್ಜಲೀಳಾ ಅಗಿತಾ ಮಾರ್ಗ ಸಾ राष्ट्रघटनाकृति शोभते भारती, भारती। महामानव महामाननवबोलती शुद्धा संगा समी भीमराजा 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 भी इतिपिशो भगवाहरहं सम्मासं बुद्धो सुगतकु लौकविदो सुगतकुलौकविदोऽनुत्तरो पुरुषदम्मसारथि सत्तादेवमनुस्सानं बुद्धो भगवाति बुद्धं सरणं गच्छामि

ೇ ಪಶಿ ಕೋಪನೆಯಕೋ ಕಚಿತ ವೇದಿತ ವೋ ವಿಣೀತಿ ಪರ್ಯಸರಣಂಗ ಗಿಪಟಿಪವಕ ಸಂಜುಪಟಿಪವ ಸಾವಕ ಸಂಗೋ ನಾಯಪಟಿಪವಕ ಸಂ सा मी पन्नो भगवतो सावक यदिदं च तारि पुरुषयुगानि एष भगवतो आहुनेयो पाहुनेयो दक्षिणेयो अञ्जलीकरणीयो अनुत्तरं पुण्यकेतं लोकसाति सङ्गं यावजीवितपर्यन्तस्वरणं गच्छामि िमाय धमा धम पटिपतिया बुद्धम पूजेमी हिमाय धम्मा धम पटिपतिया धम्म पूजेमी हिमाय धम्मा धम्मानु पटिपतिया संगम पूजेमी पदय मा पटिपत्तिया जाति जरा मरण परिमुच्चि सामी इमिना पुण्य कमेनमामी बालं समागमो संत समागमो होतुं यावन निपान प्रतिया देवो वस्तु कालेन सस्स संपत्ति हे तूच फितो भवतु लोकोच राजा भवतु दम्मिको माया बुद्धा यम कात्यायन ीरं निन्दन्धोद्धं मोटो गोवन्धोन्दीमाय धं मनोजाय कथाय सुरम्

एव मे सुमयं भगवादीं विहरतिण्डिकस्य आरामे अथ को अन्यत्र देवता अभिकन्ताय रतिया अभिकंदवन्ना केवल कप्प जेवन ओवासेत्वा येन भगवाती नुपसंकमी उपसंकमित्वा भगवंतन अभिवादेत्वा एकमंतन अठ्थासी एकमंतन तिता कोसा देवता भगवंतन गाताय अजबासी बहुदेवा मनुष्या च मङ्गलानि अचिन्तयु आकङ्कमानसोत्तानां ब्रूहि मङ्गलमुत्तमम् असेवना च बालानां पण्डितानां च सेवना पूजा च पूजनीयानां एतं मङ्गलमुत्तमं पतिरूपदे सवासो च पुे च कथपु्यता अत्यसमापणीत मंगल मुद्दम बहुसच्युपंच विनयोच सुशिक्षित सुवासिता चया वाचा येत मंगल मुद्दम माता पिता उपट्टान पुत्रदार अनाकुला च कमता येत दानं च धम्मचर्या च ज्ञातकानं च सङ्गौ अनवजानि कनि एतं मङ्गलमुत्तमम् आरतिवीरति पापामज्जपाना च संयमो अपमादौ च धम्मेशु एतं मङ्गलमुत्तमं गौरवौ च विवातौ च सन्तुष्टि च कथयुता कालेन धम्म श्रवणं एतम् अङ्गलमुत्तमं कन्ति च सोवचमणानञ्च दर्शनं कालेन धम्म साकच्चाय मङ्गलमुत्तमं तपो च ब्रह्मचर्या च प्रच्यानदर्शनं इपानसचकिर्या च एतम् अङ्गलमुत्तमम् పుట్టుస్ లోకే చిత్తయస్ కంపతి అశోకం విరజం కెమం ఏదాం మంగళముత్తమం ఏతీసాని క్వాదం పరాజిత శబ్దం శోతి గచ్చి మంగళముత్తమం సాధు సాధు సాదు नमो तस्स भगवतो अरहतो सम्मा संबुद्धस्स नमो तस्स भगवतो अरहतो सम्मा संबुद्धस्स नमो तस्स भगवतो अरहतो सम्मा संबुद्धस्स वी सबसंपती। सबसंपती। सिदिया सब रोगा विनाशा विनाशायवे भवे दिगायु दीघायु गायकम सब दुखा सब दुखा विनाशा विनाशाय भवे भवे

विपत्ति, सब संपत्ति सब संपत्ति सिद्धिया सिद्धिया सबरोगा विनाशा भवे दीघायु कं। कं। सब सब दुखा। दुखा। भवे के अनुग्रहं कत्वा शब्दुखा विनाशावे निरी मंगल परिवार

आणि निर्वाण प्राप्तीसाठी निर्वाण पंतेजी परित्राण पाठ पर बोलावा पर बोलावा।, पर बोलावा समंता, समंता चक्रवालेसु अत्रागच्छन्तु देवता सद्धम्मं मुनिराजस्स शृणन्तु सद्गमोक्षदम् धम्म श्रवण कालो अयं वदन्ता धम्म श्रवण कालो अयं वदन्ता धम्म श्रवण कालो अयं वदन्ता ये सन्ता सन्तचित्ताति शरणं शरणा एताल्लोकतरे वा भुम्मा भुम्मा च देवागुणगणगहणं गावता सभकालम् एते आयन्त देवावर कनकमये मेरुराजे वसन्तो सन्तो सन्तो सहेतुं मुनिवर वचनं सोतु मग्गसु मग्ग सभेषु चक्रवालेषु यःखा देवा च ब्राह्मणो यं मेहि कथं पुण्यं सभसम्पत्तिसाधकं सभेदम् अनुमोदित्वा रता पमादरहिता भवन्तु आरभ्यसु विशेषतो शासनमपि च लोकस्य गूढीभवन्तु सर्वदा शासनमपि च लोकञ्च च देवारकन्तु ಸದ್ದ ಸುಖೀ ಹು ಸಭೆ ಪರಿವರೆ ಅನತ್ತು ಅನಿನ್ಸುಮಾನ ಹುಭೆ ಹಿ ಜ್ಞಾತಿ ರಾಜೋರೋ ಮನುಷ್ಯ ವಮನುಸ್ಯೋ ಅಗ್ಕಥೋಚ

सबे सत्ता सुखी हों तो सबे हों तो सके मिनो सबे वधरानी पसंदी माग अच्छी दुःखमाग गमा यानी दबूता निजमागता निभुमा mm -hmm. निवाया निवंदली के सबे वबूता सुमना बों तो अतो पिसकस्तर mm -hmm. सुनंदु वासी तं दसमाए बूता निजामे तसबे में तं करो तं मांसिया बचाए दीवाचरतो चरत ये बल्ली दसमाए इने रखां पस् अकर्णं कुशलस उपसम्पदा सचित्तपर्योदपनं एतं बुद्धानशासनं धम्मचरे सुजरितनं न तं दुचरितं चरे धम्मचारी सुखं सेति अस्मि लोके परं च न तावता धर्मधरो यावता बहुपासति यो च पंलिशुत्मानं धम्मकायेन पश्यति सवे धम्मधरोति यो धं न प्रमजति साधु साधु संपत्तियो विवजन्तु सब रोगो विनाशतु माते भवंत वंतरायो सुखी दीघायु को भव अभिवादना सीधि सनिच वता पचाय रो चत्ता रो, रो भवतु सब मंगल रक्षन्तु सब देवता सब बुद्धान धम्मान संघान भावेन सदा सोत्ति भवन्तु ते तुमा धम्मा संघान भावेन सदा सोत्ति भवन्तु ते पुन्हा सर्वांच्या इच्छा आकांक्षा पौर्णिमेच्या शीतल चंद्राप्रमाणे पूर्ण होत वृद्ध बलाने धम्म बलाने संघ बलाने तुम्हा सर्वांचे कल्याण हो मंगल हो मंगल हो सुखी हो साधू साधू वीस ते पंचवीस मिनिट हात पडा आणि ऐकायला सांगा मोकळे बघा हात पडा आपल्या ठीक है